या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाढ्यापहा शुक्ला ब्रह्मविचारसार परमा आढ्यां जगद्व्यापिनी वीणा पुस्तकधारिणीम् अभयताम् जाढ्यान्धकार्यापहाम् हस्ते स्फाटिकमालिका विदधतीं पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम्। धन्यवाद महोदय। अस्तु। अग्रे अधुना संस्थानगीतिका दीपक कुमार महोदय करिष्यति। दीपक महोदय। महोदय नमो नमः सर्वेभ्यः। संस्थान गीतिका। श्रुति सार भार विचार हारम ग्राहयत प्रतिपलमलम निज संस्कृतिं जनमोहिनीं वर्धयत कविकुलकलम ऋषि मुनि महापुरुषादिभूषित संस्कृतं जनयत श्रुतं संस्थान में तत् जयत भुवि उत्तर प्रदेश जमाद्भुतम वसुधादि कवि कमनीय रचना सारे कंगुड़ी मंदिरम भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत कवि संस्कृतम संस्थान में तत् जयत भुवि उत्तर प्रदेश जमात भूतम प्राकृतिक कवित्व विकासकम मृदुपाली काव्य विभावकम पुरुषार्थ पथ संसर्जकम प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनम् अलौकिकं बुध भाषितं संस्थान में तत् जयतु भुवि उत्तर प्रदेश जमाद्भुतम् योग्य प्रयोग्य पुराहिताय पुरोहितादिषु राष्ट्रवैभव रक्षकं निद्रा निमीलित चक्षुषां द्रुतमेव नेत्र विमोचकं साहित्य दर्शन मूलभीति नवीन कवि गुण शोधकं संस्थान में तत् जयतु भुवि उत्तर प्रदेश जमाद्भुतम् संस्थान में तत् जयतु भुवि उत्तर प्रदेश जमाद्भुतम्। धन्यवादः। अस्तु। धन्यवादः भवतेऽपि। स्वागतमस्ति भवतां समेषामपि अद्यतन सद्यस्क कक्षायाम्। एक निमेष। तर्हि वयं गतदिवसे किं किं पठितवन्तः इत्यस्य पुनस्मारणं करिष्यामः। कस्यचिदपि स्मरणे अस्ति? महोदय
साकं सार्धं समं विना योगे एतस्य सह समं साकं तद् सार्धं योगे अहं मित्रेण सह विद्यालयं गच्छामि। अहं साकं एतानां शब्दानां प्रयोगं यथा अहं मित्रेण सह विद्यालयं गच्छामि, अनन्तरं वर्णपरिभाषा, तत्पश्चात् महेश्वरसूत्रस्य उच्चारणम्, अनन्तरं लट् लकार यथा वन्दते वन्द्यन्ते वन्दन्ते, तत्पश्चात् वचन पुरुष इत्यादयः वयं पठितुं। सम्यक्। अनेन किं भवति पुनस्मारणेन ये किञ्चित् विस्मरन्ति अथवा न भवति, तथा च अस्माकमपि किञ्चित् एकवारं पुनस्मारणेन मनसि तत्र आगच्छति। अस्तु, तर्हि अत्र वयं पश्यामः वर्णपरिभाषां पठितवन्तः। वर्णपरिभाषायाः अनन्तरं तत्र पाणिनीयशिक्षानुसारं कति भेदाः वर्णानां भवन्ति, 63 अथवा 64 वर्णाः भवन्ति। तस्मिन् 21 स्वराः, व्यञ्जनानि 33, अयोगवाहाः 4, यमाः 4। अनन्तरं तत्र एवमेवं सर्वमपि दृष्टवन्तः। ये न दृष्टवन्तः ते ह्यस्तनीयां कक्षां तत्र पश्यन्तु। ततः परं वयं माहेश्वरसूत्राणि पठितवन्तः। इतोपि लट्लकारस्य वन्द नाम आत्मनेपदीनां धातूनां रूपाणि वन्द लभ इत्यादीनां धातूनां वयं प्रयोगं दृष्टवन्तः कथम् अभवत् इति। अनन्तरम् अजन्तपुल्लिङ्गतः इतः मन्ये आरम्भः करणीयः आसीत्। अद्य इतः आरभ्य वयं नाम शब्दरूपाणाम् अथवा संज्ञायाः अथवा सुबन्तानाम् अद्य वयं प्रयोगं पश्यामः। तर्हि अत्र पश्यामः चेत् अत्र सर्वे पठितुमेव आगताः अथवा केवलं द्रष्टुम् आगताः? तदर्थमेव पृच्छामि, येन भवन्तः उच्चारणं कुर्वन्तु, तत्र केवलं दर्शनार्थं न। वारं वारं वदामि, संख्या न्यूना एव भवेत्, समस्या नास्ति, किन्तु आगच्छन्ति चेत् पठन्तु। अब अधुना अत्र पश्यामः चेत् अकारान्त पुल्लिङ्गशब्दाः सन्ति। अकारान्त किमर्थम्? अकारः एतेषां शब्दानाम् अन्ते अस्ति। देव वकारात् परम् अकारः, नर अकारः, पकारात् परम् अकारः अस्ति, ककारात् परम् अकारः, नाम अत्र सर्वत्रापि किमस्ति? अकारान्तः अस्ति। तर्हि पुल्लिङ्गशब्दः एते सन्ति, अतः अकारान्त पुल्लिङ्गशब्दाः यथातः लिखितम् अपि अस्ति। येषां शब्दानाम् उच्चारणेन अन्ते अकारः प्राप्यते ते अकारान्ताः। अब यतो हि अकारान्त शब्दानां वयम् अधिकाधिकं तत्र प्रयोगं कृतवन्तः। प्रातिपदिकार्थ लिङ्ग परिमाण वचन मात्रे प्रथमा इत्यनेन सूत्रेण यदा वयं पश्यामः तर्हि प्रातिपदिकार्थ न तु प्रातिपदिकार्थरूपेण संज्ञारूपेण वयं सर्वमपि संज्ञा कस्यापि नाम न यथा पठितवन्तः, किसी व्यक्ति वस्तु अथवा स्थान के नाम को संज्ञा कहते हैं। तर्हि तत्र तथैव अस्ति। अत्रापि अकारान्त पुल्लिङ्गे एव आगच्छन्ति अधिकाधिकाः। अकारान्ते इकारान्तेपि आगच्छन्ति, मुख्यरूपेण अकारान्ते एव भवन्ति न, यथा सोहनः, मोहनः, गौरवः, दीपकः, देवेशः इत्यादिकं पुल्लिङ्गे न, चषकः, चमसः तु अत्र अकारान्त पुल्लिङ्गशब्दाः एते सन्ति। इकारान्त पुल्लिङ्गशब्देषु आगच्छामः तदा इकारान्त पुल्लिङ्गेषु किं भवति? प्रथमा एकवचने इति अत्र पश्यामः तदा यथा गिरिः, कविः, सारथिः, यतिः, कपिः, अरिः, अतिथिः, सेनापतिः, नरपतिः, भूपतिः, इतोपि मुनिः, ऋषिः। अत्र किमस्ति? इकारान्तपदानि सन्ति। अत्र किमर्थं विसर्गः किमर्थम् अस्ति? यतोहि यदि विसर्गः न भविष्यति नाम सुप्रत्ययः तत्र अत्र न भविष्यति तावत्पर्यन्तं तु वयम् अत्र न कर्तुं शक्नुमः न, पदसंज्ञा भविष्यति एव न। इकारान्त पुल्लिङ्ग शब्दानां वयम् एकवचनस्य एकवारं वाक्यप्रयोगं कुर्मः। यथा वाल्मीकिः, रामायणस्य लेखकः वाल्मीकिः अस्ति। हिमालयः गिरिः अस्ति, अथवा
कपिः शृणोति, मुनिः वदति अथवा ऋषिः वदति, कपिः शृणोति। एवमेव अत्र इकारान्तशब्दानां वयम् अभ्यासं करिष्यामः। अत्र वाक्यानि दत्तानि सन्ति। एतेषां वाक्यानाम् आधारेण भवन्तः इकारान्तपदम् उपयुज्य वाक्यानि वदन्तु। कः आरम्भं करिष्यति? अहं वदामि गुरुदेव। ज्योत्स्ना वर्मा महोदय। ऋषिः श्लोकम् उच्चरति। ऋषिः श्लोकम् उच्चरति, उच्चारयति। आम्। अस्तु। शिक्षानायक, स्वास्थ्यं समीचीनं नास्ति किं भवत्याः? न महोदय, स्वास्थ्यं समीचीनं नास्ति। प्रतीयते। अस्तु। शिक्षानायक। परश्वः मम गृहे परह्य मम गृहे अतिथयः आगतवन्तः। अतिथयः अहम् उच्चारणं न कर्तुं शक्नोमि महोदय, किमर्थं न जानामि। अतिथयः। एकवचने वदतु। आरम्भे समस्या यत्र भवति सर्वेषां समस्यानां समाधानमस्ति। सर्वासां समस्यानां। अस्तु। परह्य मम गृहे अतिथिः आगतवान्। अथवा अतिथिमहोदयाः आगतवन्तः। प्रायः तु इकारान्त बहुवचने एव, उच्चारणे काठिन्यं नास्ति, केवलं किञ्चित् विचिन्त्य वदति चेत् सम्यक् उच्चारणं भविष्यति। अतिथिः, अतिथि, अतिथयः, मुनिः, मुनि, मुनयः, ऋषिः, ऋषि, ऋषयः। आनन्दकुमारी कैप्टन महोदय। आं महोदय। महाभारतस्य युद्धे श्रीकृष्णः अर्जुनस्य सारथिः आसीत्। सम्यक्, शोभनं। दीपक कुमार महोदय। भूपतिः प्रजानां पालनं कुर्वन्ति। भूपतिः प्रजानां पालनं कुर्वन्ति, प्रजापालनं कुर्वन्ति, करोति। भूपतिः अस्ति न, भूपतयः न सन्ति। भूपतिः प्रजापालनं करोति। सम्यक्, समीचीनम्। अग्रे कः वदिष्यति? गौरव महोदय। सेनापति युद्ध स्थले युद्धति। युद्धं करोति अथवा नेतृत्वं करोति। सेनापतिः युद्धस्थले नेतृत्वं करोति। सम्यक्, शोभनं। विजय कुमारी महोदय। व्याधि अस्ति चेत् औषधं करोतु। व्याधिः अस्ति चेत् औषधं स्वीकरोतु। आम्, सम्यक्, समीचीनं। वाणी श्रीदेवी महोदय, भवती अद्य या पूर्वम् आगच्छति स्म सा एव अस्ति महोदय अथवा अन्या काचित् नवीना? अस्तु। इदानीं वयम् अत्र पदानि दत्तानि सन्ति। एतानि पदानि उपयुज्य वाक्यं वक्तव्यं। यथा प्रथममस्ति वाक्यं कविः इति पदमस्ति। कविः काव्यं लिखति, उदाहरणरूपेण अत्र दत्तमस्ति। एवमेव कपिः, रविः, व्याधिः, प्रतिनिधिः, वनस्पतिः, भूपतिः, ध्वनिः, उपाधिः, जलधिः, एकम् एकं पदं भवन्तः उपयुज्य वाक्यं वदन्तु। वाणी महोदय। नवीना अहं नवीना अस्मि। अस्तु, अद्य प्रथमं वारम् आगतवती? आम् महोदय। अस्तु, तर्हि भवती कक्षायाः अन्ते स्वपरिचयं कृपया वदतु न। येन अहं शिक्षानायक वदतु। अग्निः देवानाम् आह्वानं करोति। अग्निः देवानाम् आह्वानं करोति। अस्तु, सोनाली महोदय।
सोनाली जाधव, सुधा सिंह महोदया, सुधा महोदय, इंदिरा कृष्णन महोदय, कृपया सर्वे समयेन उत्तिष्ठन्तु, समयेन आगच्छन्तु, अनन्तरं वदन्तु अपि वाक्यानि। हरि ओम् महोदय, नितरां श्रुति नास्ति महोदय, नितरां श्रुति नास्ति। इदानीं रविः उदेति। रविः उदेति, सम्यक्, समीचीनं। किं मम ध्वनिः सम्यक् न गच्छति वा? न महोदय, only if I put the phone to the ear, I can hear. Some problem with the set, Mahodaya, mobile set. अच्छा, अस्तु। Right. गौरव महोदय, भवान् वदतु। कपि वनं गच्छति। कपिः वनं गच्छति, अस्तु। देवेश महोदय। आं महोदय, नमो नमः। वाक्यं वदतु, नमो नमः अनन्तरम्। आं महोदय, कपिः फलं खादति। भवान् न खादति किम्? नास्ता करोमि महोदय। तदेव तु वदामि, भवान् अपि खादति। स्वल्पाहारं करोमि, नास्ता किम् अस्ति? न अल्पाहारं, नास्ता हिंदी शब्देन, उर्दू। तर्हि उर्दू किमर्थम् अत्र वदति? हिंदी लचीला भाषा तर्हि सम्यक् भाषा आगतवान्। लचीला नास्ति। इदानीं संस्कृतं पठति चेत् संस्कृतेन व्यवहरतु। इदानीमेव लचीला करोति। हिन्द्यां तदर्थमेव असम्यक् स्थितिः समुत्पन्ना। हिन्द्याम् आङ्ग्लमपि उपयुज्य वदन्ति, उर्दूमपि उपयुज्य वदन्ति, अनन्तरं वदन्ति आङ्ग्लं संस्कृतं कठिना भाषा, शुद्धां हिन्दीं भाषां यदि भवन्तः वदिष्यन्ति चेत् संस्कृतनिष्ठपदानि तत्र भविष्यन्ति एव, तर्हि क्लिष्टता आगमिष्यति एव न। अस्तु, चलतु अग्रे। सीमा महोदय, भवती एकं पदम् उपयुज्य वाक्यं वदतु, शीघ्रम्, अनन्तरम् अग्रे चलामः। कविः काव्यं श्रावयति। कविः काव्यं श्रावयति, सम्यक्, शोभनम्। इदानीम् उकारान्तपुल्लिङ्गशब्दाः। वदतु महोदय। भूपतिः प्रजां रक्षन्ति। भूपतिः प्रजायाः रक्षणं करोति अथवा प्रजां रक्षति, द्वयमपि समीचीनं न? विभज्य प्रयोगमपि कुर्मः, तदा भूपतिः प्रजानां रक्षणं करोति। विभज्य प्रयोगं न करोति चेत् भूपतिः प्रजाः रक्षति। उकारान्त पुल्लिंग शब्दाः। यशोदा महोदय अपि वक्तुम् इच्छति वा? अन्ये म्यूट् भवन्तु, उक्त्वा साक्षात् म्यूट् भवन्तु, ध्वनिः न आगच्छेत्। नमो नमः महोदय, भवतः ध्वनिः सम्यक् आयाति। अस्तु, ध्वनि शब्दं स्वीकृतवती। वाह, शोभनम्। अहं चिन्तितवान्, तस्मिन् ध्यानं न दत्तवान्। किन्तु ध्वनिः मन्ये स्त्रीलिङ्गशब्दः, इकारान्तः तु अस्ति। एकवारम् अहं पुल्लिङ्ग खलु महोदय? एक निमेष अहं पश्यामि, तदेव संशयः न स्यात्। महोदय, अत्र लिखितमस्ति यत् इकारान्त शब्दानां न तु पुल्लिङ्गं न तु स्त्रीलिङ्गम्। कुत्र? अत्र अत्र लिखितमस्ति। महोदय, इकारान्त शब्दान्
किन्तु वयं तत्र पठितवन्तः पुल्लिङ्गे एव तु चलति, तर्हि पुल्लिङ्गस्य एव चलिष्यति। हा, ध्वनिः पुल्लिङ्गे एव अस्ति। शब्दः निनादः निनद ध्वनिः ध्वान रवः स्वानः निर्घोषः नादः प्रत्ययः तुमुलः घोषः इत्यादयः शब्दाः तत्र ध्वनेः पर्यायवाचिनः सन्ति। सम्यक्, उत्तमम्। अग्निः अपि किम्? अग्निः न, अग्निः शब्दः निनादः ध्वानः ध्वान् रवः निर्घोषः नादः तुमुलः घोषः अग्निः इति तु नास्ति, शब्दस्य पर्यायवाची। अहं पृच्छामि यत् अग्निः तु स्त्रीलिङ्गे एव चलति शब्दरूपम्। आग अग्निः स्त्रीलिङ्गे कथं? पुल्लिङ्गे अस्ति, पुरुषः अस्ति अग्निदेवः वायुदेवः। अस्तु, अनेन जानातु न। अग्निदेवी कदापि श्रुतवती किम्? आग की देवी सर्वत्र वदन्ति न, देवता इति वदन्ति, अज्ञानम् अस्ति न, देवः भवति न, वायुदेवः अग्निदेवः अग्नये स्वाहा वदन्ति न, सर्वम् देवानां तत्र यत्र भवति आहुतिः। उकारान्तपुल्लिङ्गशब्दाः, उकारान्तपुल्लिङ्गशब्दानाम् इदानीम् एकवचने अभ्यासं पश्यामः। यथा दूरवाण्यां तत्र न दृश्यते। हाँ, आम्रतरुः अस्ति अथवा आम्रस्य तरुः अस्ति। वृक्षः अस्ति न, वृक्षस्य पर्यायवाची शब्दः। पूर्वमेव अपि अहम् उक्तवान् आसं यत् प्रायः ये तस्य पर्यायवाचिनः शब्दाः भविष्यन्ति तस्मिन्नेव लिङ्गे भविष्यन्ति। यदि स्त्रीलिङ्गे अस्ति तर्हि तस्य पर्यायवाचिनः शब्दाः प्रायः, यतोहि सर्वदा न भवति, यदा कदा तस्य अपवादस्वरूपेण कानिचन शब्दानि पदानि भवन्ति, उपवादस्वरूपेण भवति, किन्तु प्रायः अधिकाधिकं तत्र एवमेव भवति। तरुवृक्षस्य पर्यायवाची तरुः अस्ति। वृक्षः इति अकारान्तः, अत्र उकारान्तः। आम्रतरुः अस्ति अथवा आम्रस्य तरुः अस्ति। भिक्षुः याचति, अत्र याच धातु उभयपदी अस्ति, तर्हि याचते अथवा याचति द्वयमपि प्रयोगं कर्तुं शक्नुमः। शिशुः पश्यति अथवा शिशुः हसति। भवतः सर्वान् एव पश्यन् अस्ति अयं बालकः न, बहुत सम्यक्। एते सर्वे अत्र संस्कृतकक्षायाम् आगत्य हिन्द्यां वार्तालापं कर्तुम् इच्छन्ति, तदर्थमेव हसति। एते सन्ति, पश्यन्तु एतान् सर्वान्। इदानीम् AI द्वारा बहु निर्मितं चलचित्रं वैरल् भवति। भवन्तः तत्र यदा सोशल मीडियायां रक्षन्ति सर्वत्र द्रष्टुं शक्नुवन्ति। कस्य बालकः अस्ति? भवान् अन्वेषणं करोति, तस्मिन् विषये अहं न जानामि न। वयं तु अत्र केवलं पठनं पाठनं कुर्मः। भवान् ज्ञातुम् इच्छति चेत् अन्वेषणं करोतु, मिलतु। उकारान्तपुल्लिङ्गशब्दानां प्रथमा एकवचने केषाञ्चन पदानाम् अत्र वयम् अभ्यासं कुर्मः। पदानां नाम अस्य वाक्यप्रयोगं कुर्मः। किमर्थं पदानामेव? यथा गुरुः, भानुः, विष्णुः, भिक्षुः, इषुः, साधुः, तरुः, परशुः, दयालुः इत्यादीनि पदानि सन्ति। इत्यादयः न, इत्यादीनि पदानि, सम्यक् एव, इत्यादीनि पदानि सन्ति। यतोहि तत्र किमस्ति, विशेषणविशेष्यानुसारं वाक्यं वक्तव्यं भवति न। यदा कदा पुल्लिङ्गे अस्ति चेत् पुल्लिङ्गस्य न, यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। तर्हि बहवः वदन्ति कोऽपि वार्ता नास्ति महोदय, कोऽपि वार्ता न, अथवा किमपि वार्ता नास्ति महोदय, न, समीचीनं नास्ति। वार्ता अस्ति स्त्रीलिङ्गे, अतः तत्र भविष्यति कापि वार्ता नास्ति न, कोऽपि विषयः नास्ति, अथवा कोऽपि विषयः अस्ति चेत् पाठयतु। तद् विषयः न पुल्लिङ्गे, अतः कः अपि, कोऽपि इति भवति।
नपुंसकलिंगे किमिति चलति न, किमपि पुस्तकं ददातु, कोई भी पुस्तक दे दीजिए न, तर्हि कोऽपि कापि किमपि एवं तत्र प्रयोगः भवति। अतः विचिन्त्य एव वक्तव्यं भवति। यथा आदिशब्दरूपस्य त्रिषु लिङ्गेषु भवति न, इत्यादयः, इत्यादीनि पदानि न, इत्यादयः शब्दाः, एवं प्रकारेण। इदानीं वयम् उकारान्त पदानां वाक्याभ्यासं कुर्मः। अत्र वाक्यानि दत्तानि सन्ति, भवन्तः एतेषां वाक्यानुसारं नवीनमपि वाक्यं वक्तुं शक्नुवन्ति अथवा आरम्भिके एतेषां वाक्यानामपि उच्चारणं कर्तुं शक्नुवन्ति। तर्हि देवेश महोदय आरम्भं करिष्यति। देवेश महोदय। महोदय। कुत्र अटति भवान्? चिन्तयति यत् महोदय तु न नाम स्वीकरिष्यति। महोदय आवाज ध्वनि न आगच्छति प्रापर। मम ध्वनि न आगच्छति किम्? अन्ये वदन्तु। सम्यक् अस्ति महोदय। यदा भवान् इत्युक्ते वाक्यप्रक्षालनं कुर्वन् आसीत् किम्? मम क्षेत्रे बारिश अभवत्, नेटवर्क नास्ति। अच्छा, वर्षा अभवत्। वर्षा अभवत्। वर्षा अभवत् विगत 2 दिवसे विगतेभ्यः दिवसेभ्यः वर्षा भवति। वर्षा भवति, यस् महोदय। दिवसेभ्यः वर्षा भवति। चलतु, यशोदा महोदया वदिष्यति। तर्हि हस्तम् अधः करोतु न भवान्। किमर्थं हस्तम् उत्थापितवान्? हस्तम् अधः करोतु। भानुः जगच्चक्षुः। किं? भानुः जगच्चक्षुः। भानुः जगच्चक्षुरस्ति। अस्तु, विजयकुमारी लक्ष्मी महोदय। विष्णुः क्षीराब्धि अधिवसति। विष्णुः क्षीरसागरम् अधिवसति। यदि तत्र अधि इत्यादीनाम् उपसर्गाणां वसधातुना सह प्रयोगं कुर्वन्ति तदा तत्र द्वितीया विभक्तिः भविष्यति, उपान्वद्याङ् वसः इति सूत्रेण। तर्हि उप, अनु, आ, अनु, आ, उपवसति, अनुवसति, आवसति, अधिवसति न, एतेषाम् उपसर्गाणां प्रयोगे तत्र द्वितीया विभक्तेः प्रयोगः भवति। अधितिष्ठति। अधितिष्ठति। तर्हि तत्र क्षीरसागरम् अधितिष्ठति। यदि तत्र तु स्था धातोः प्रयोगः अस्ति, अधि उपसर्गस्य नाम प्रयोगे तत्र द्वितीया तदेव अधिशेते, अधितिष्ठति इत्यादीनां तत्र प्रयोगे द्वितीया विभक्तेः प्रयोगः भवति। शिक्षानायक भवती वदतु। साधुः जपन् न जल्पति। किं? साधुः जपन् न जल्पति। साधु जपन् न जल्पति। अस्तु, सम्यक्, समीचीनं। सत्प्रत्ययस्य प्रयोगं कृतवती। सुधा महोदय। यः वदति साक्षात् स्वयमेव हस्तमधः कुर्यात्, अनेन समस्या न स्यात्। भानुः पञ्चवादने उदेति। भानुः पञ्चवादने उदेति। अस्तु, सम्यक्। दीपक महोदय। वायुः शीतलम् इदानीं वहति। वायुः शीतल
शीतलं किं वायुः इति तु तत्र वायु शीतलम् इति भविष्यति। शीतलं वायु आं महोदय। प्रवहति। देवेश महोदय। आं महोदय, गुरुः मित्रवत् अस्ति। गुरुवः मित्रवत् अस्ति, गुरु मित्र के समान होता है। कः उक्तवान्? भवान्? आं महोदय। गुरु गुरु भवति, चेला चेला भवति। अन्ये सर्वे नाम तत्र एकः श्लोकः अस्ति, लालयेत् पञ्चवर्षाणि 10 वर्षाणि च ताडयेत् प्राप्ते तु 16 वर्षे पुत्रं मित्रवदाचरेत्। तर्हि पिता मित्रवत् भवितुं शक्नोति, किन्तु गुरुः तु सर्वदा गुरुः एव। मित्रवत् आचरणं करिष्यति तदा न पाठनं कर्तुं न शक्नोति, सः आज्ञां न स्वीकरिष्यति। नाम तथा आदेशः तस्य सर्वदा न स्यात्, किन्तु अधिकः नाम मिलापः भवति न, तदा सम्माननं न भवति, अपमाननमपि कर्तुं शक्नुमः अनवधानवशादपि न। अतः किञ्चित् दूरी भवेत्, मित्रवत् न भवेत्। मम अभिप्राय मित्रवत् न भवति, मम अभिप्राय वाक्यं भवति। अच्छा, वाक्यम् अस्तु, सम्यक्, समीचीनं। तर्हि सुधा महोदया। जी महोदय। गुरुः प्रश्नं पृच्छामि। गुरुः प्रश्नं पृच्छति। गुरुः प्रश्नं पृच्छति अथवा शिष्यः प्रश्नं पृच्छति? गुरुः प्रश्नं पृच्छति और शिष्यः प्रश्नं पृच्छति, दोनों। गुरुः प्रश्नं पृच्छति, शिष्याः उत्तरं ददति। वाह, शोभनम्, उत्तमम्। चलतु, अन्यः कः अवशिष्टः? गौरव महोदय, शीघ्रं वदामः। अहं तु गौरव महोदय शीघ्रं। भानुः पूर्व उदेति। भानुः पूर्वदिशि उदेति। पूर्वदिशि उदेति। ज्योत्स्ना महोदय। शम्भोः अपरं नाम आशुतोषः अस्ति। शम्भोः अपरं नाम आशुतोषः अस्ति। अस्तु, सीमा महोदय। मम गुरु छात्रान् न ताडयति। छात्रान् न ताडयति। अस्तु, ताडनम् आवश्यकं नास्ति, किन्तु यदि तथा कुर्वन्ति चेत् तदपि आवश्यकम्। अनुष्ठे भवती न वदिष्यति किं? केवलं श्रोतारूपेण अद्य आगता। महोदय, साधुः दयालुः अस्ति। साधुः दयालुः अस्ति। अस्तु, सुजीत महोदय। सुरभि महोदय वदिष्यति। सुरभि महोदय। ज्योत्स्ना महोदय उक्तवती वा न? आम् उक्तवती। अस्तु, चलन्तु तर्हि अग्रे चलामः। इदानीम् उकारान्त पदानाम् उदाहरणानुसारं वयं वाक्येषु प्रयोगं कुर्मः। अभवत् उकारान्त तु अभवत्, तर्हि पुनः किमर्थं? ऋकारान्तपुल्लिङ्गशब्दाः। यथा ऋकारान्तशब्दाः कथं, शब्दानां रूपाणि कथं चलन्ति इति पश्यामः। भ्रातृ इति ऋकारान्तः, भ्राता। नेत्री नेता, अभिनेत्री अभिनेता। रामः लक्ष्मणस्य भ्राता अस्ति, अभिनेता भाषते। दाता, दात्री इति पदमस्ति। दाता भिक्षां ददाति। इदानीं
अत्र प्रथमा एकवचने केषाञ्चन पदानाम् अभ्यासं कुर्मः। यथा कार्यकर्त्री कार्यकर्ता कार्यकर्ता, पितृ पिता, श्रोत्री श्रोता, नियंत्री नियंता यः नियंत्रणं करोति, ज्ञात्री ज्ञाता यः यस्य पार्श्वे ज्ञानम् अस्ति अथवा यः जानाति, अध्येता यः अध्ययनं करोति अध्येता, भ्राता जानन्ति एव, जामाता इत्यपि जानन्ति मन्ये न, पुत्र्याः पतिः जामाता न, यह कानूनन पुत्रः भवति, सन इन ला कानून में पुत्र हैं अथवा कानूनी पुत्र हैं। तथा नास्ति किंतु कानून नाम इत्युक्ते नियमानुसारं विधेरनुसारं पुत्रः। आंग्ले शब्दाः एव न सन्ति तेषां पार्श्वे, सन इन ला, फादर इन ला, कानून के हिसाब से हाँ तू सर्वमपि योजयतु तत्र फादर मदर ब्रदर सिस्टर इत्यादिकं अत्र सर्वेषां कृते अत्र पदानि सन्ति। इदानीं वाक्यप्रयोगं कृत्वा वयम् अभ्यासं करिष्यामः। ऋकारान्त पुल्लिङ्गशब्दाः अत्र दत्ताः सन्ति, एतेषां पदानां वयं प्रयोगं कुर्मः। अग्रिमे मासे अहं चिन्तयामि अग्रिमे मासे स्यात् प्रथमस्तरस्य कक्षा। हरि ओम महोदय, कक्षा चलति? ध्वनि न श्रूयते। अहं वार्तां करोमि भवता साकं 9 वादने। अधुना ध्वनि आगच्छति? अस्तु, दूरवाणी आगता आसीत् एकस्य महोदयस्य। तर्हि अत्र भवन्तः वाक्यप्रयोगं कुर्वन्तु। कः वदिष्यति? शिक्षे वदतु, आरम्भं करोतु। नेता सर्वदा असत्यं भाषते। सर्वदा सत्यं भाषते, अस्तु, किन्तु तेषां पुरतः मा वदतु। अस्ति, सम्यक् एव, किन्तु तेषां पुरतः न वक्तव्यम्। महोदय, अहं वदामि। अध्येता गुरोः समीपं गत्वा अध्ययनं करोति। अध्येता अध्ययनं करोति। कुत्र अध्ययनं करोति? गुरोः समीपं। न तत्र उपाध्यायात् अधीते, तत्र पंचमी विभक्तेः प्रयोगः भवति। यदा विधिपूर्वकं कश्चित् पठति न, तदा यः पाठयति न, यस्य पार्श्वे गत्वा पठति, तत्र पंचमी भवति। उपाध्यायात् अधीते, शिष्यः उपाध्यायात् अधीते अथवा गुरोः अधीते, एवं तत्र प्रयोगः भवति। सम्यक्, समीचीनम्। हाँ, गौरव महोदय। गुरु साहित्यस्य ज्ञाता अस्ति। गुरुः साहित्यस्य ज्ञाता अस्ति। अस्तु, शोभनं। यशोदा महोदय। वयं सर्वे संस्कृत अध्येतारः स्मः। समीचीनं। देवेश महोदय। मम भ्राता बहु खादति। बहु खादति अथवा बहु खादति? बहु खादति। अरे भ्राता कथं बहु खादति? बहु इत्युक्ते नाम पुत्रवधूः न, पुत्रवधू अथवा भ्रातुः अनुजस्य पत्नी अपि वधू इत्यपि वक्तुं शक्नुमः। नो न महोदय, मम अभिप्राय मीन्स भेरी, बहुत ज्यादा। भेरी भेरी इति वक्तुम् इच्छति चेत् बहु वदतु, उकारान्तं करोतु। बहु करिष्यति चेत् बहु खादति न, अपने लड़के की पत्नी को खाते हैं अथवा अनुजस्य पत्नीं खादति न, तर्हि बहु वदिष्यति चेत् तदेव ज्ञानं भविष्यति। बहु खादति,
बहु क्यों खाओगे, खाना नहीं है? हाँ, भोजनम नास्ति किम? भोजनम् अस्ति महोदय, मम अभिप्रायः अस्ति न अत्यधिक। तु अभिप्राय भवता न स्यात्। बहु ह्रस्व उकारान्तं वदतु, तदर्थमेव वदामि। एकस्याः मात्रायाः कः प्रयोगः इदानीं भवन्तः दृष्टवन्तः न, एक मात्रा का क्या प्रयोग है ना, हाँ यहाँ तक कि महोदय। अनुस्वार नहीं लगाने से, तदपि त्यजन्तु। वेदे तत्र स्वराणां भेदकारणात् हाँ महोदय। इन्द्रशत्रुवर्धस्व इति मन्त्रस्य यदा पाठः भवति स्म, तत्र उदात्त अनुदात्त भेदेन न, तत्र यः इन्द्रं मारयितुं न यस्य जन्म अभवत् अथवा जन्म कारितवन्तः, किन्तु सः इन्द्रात् तस्य वधः अभवत्। कथनस्य आशयः केवलं यदि उच्चारणस्य भेदेन अभवति, नाम उदात्त अनुदात्त स्वरित भेदेन एवम् अभवत्, तर्हि अनुस्वारस्य अथवा मात्राणां भेदेन तु बहु किमपि भविष्यति। इदानीम् उदाहरणं भवान् दृष्टवान्। अतएव वदामि बारम्बारम्, उच्चारणस्य विषये अहं तदर्थमेव बारम्बारं बोधयामि। न अनुष्ठे भवती वदतु, बहु हसति अन्येषाम् उपरि। आं महोदय। आं महोदय। गुरुः नहीं, क्षम्यतां, श्रोतः कथां शृणोति। श्रोता कथां शृणोति। अच्छा, भवती चिंतितवती ये श्रोता है, इसको हम श्रोता कर दें ना, इससे काम थोड़ा सा बदल जाएगा। किम अत्र तु एतत् लिखितमेव अस्ति, श्रोता कथां शृणोति। भवती किं वदति अत्र? महोदय श्रोता ही बोले। श्रोता। हाँ महोदय, नकल करोमि। तत्र भवती श्रोता इत्युक्ते कथं भवेत्, श्रौतावत् भवेत्, अथवा यः श्रवण मनन निदिध्यासन पूर्वकं तत्र पठति न। वक्ता श्रौता इदानीं यथा मीडिया मध्ये कथावाचकानाम् अभवत्, अथवा अनिरुद्धाचार्यः किम् उक्तवान् तस्य इदानीं सर्वत्रापि भवति, अथवा किं नाम प्रेमानन्दमहाराजस्य, यतोहि ते जानन्ति, ते एतेषां प्रभावः अधिकः भवति, जनेषु रुचिः वर्धिता अभवत्, अतः रुचिः। न महोदय, मम शिष्य रामभद्राचार्य। भवतः शिष्यः? हाँ महोदय। भवान् किं वदति? महोदय, स्मरणे अस्ति वा न? भवान् तस्य रामभद्राचार्य महोदयस्य गुरुः अस्ति? हाँ महोदय, गुरुः अस्ति। इदानीमपि एतस्य मनसि नास्ति। यथा अनिरुद्धाचार्यस्य कथायां गच्छन्ति न, वदन्ति महोदय मेरे चरणों में आपका कोटि कोटि प्रणाम न, तो तथैव भवान् अपि वदति तादृशमेव। भवतः स्मरणे नास्ति, भवान् किं वदति? भवान् तस्य शिष्यः अथवा गुरुः? शिष्यः। इदानीमपि न अवगतवान् एषः। चलतु अग्रे चलामः। इदानीम् अत्र पदानि दत्तानि सन्ति, एतेषां पदानां वयं वाक्यप्रयोगं करिष्यामः। तर्हि एकमेकं पदं वदन्तु, येन उक्तवन्तः। आनन्दकुमारी कैप्टन महोदय। आं महोदय। मम भ्राता संगणक यात्रिकः अस्ति। यान्त्रिकः अस्ति मतलब इंजीनियर। सम्यक्? आं सम्यक्, समीचीनं। भवती वदति चेत् अवगच्छामि। केचन एव वदन्ति येषाम् अवगमनं न भवति, तदा वदामि अरे वक्तुं किम् इच्छसि, हिन्द्यां वदतु, अहं संस्कृतेन परिवर्तनं कृत्वा वदिष्यामि। सर्वेषां उत्तमं, समीचीनं, धन्यवादः। सुरभि महोदय, भवती अपि आगतवती चेत् वदतु। सोनाली महोदया, अत्र तु प्रसादः अपि न लभते कि गए सुने कथा
और प्रसाद खा करके चले आए, तो हम तो प्रसादमपि दातुं न शक्नोमि। व्यवस्था अस्ति मम पार्श्वे, प्रतिदिनं पूजां करोमि, तदा स्थापयामि किशमिश इत्यादिकं, किन्तु आन्लैन् अस्ति अतः प्रेषयितुं न शक्नोमि। अतः प्रसादमपि न स्वीकुर्वन्ति चेत् किमपि अत्र आगतवन्तः चेत् वदन्तु वाक्यानि। न सोनाली महोदय, भवत्याः का समस्या? तस्याः तु स्वास्थ्यं समीचीनं नास्ति इति कारणात् मन्ये स्यात्। न महोदय, अहं पाठशालायाम् अस्मि न, तर्हि उत्तरं दातुं न शक्नोमि। उत्तरं दातुं कक्षामध्ये अस्ति न, तर्हि कक्षायाम् अस्तु अस्तु स्वीकरोतु। न तदेव यत् स्यात्, भवन्तः वदन्ति यत् इयं समस्या अस्ति, एतदर्थं न वक्तुं न शक्नोमि, तदा तु जानामि, न वदिष्यन्ति चेत् कथं ज्ञानं भविष्यति। अस्तु। हाँ महोदय, अष्टवादने मम अस्ति, 8:30 पर्यन्तम् अहं वक्तुं शक्नोमि। अनन्तरं 8:30 कक्षा सार्धष्टवादनतः 9:00 पाठयामि। 9:00 अस्तु, शोभनम्, उत्तमं, पाठयतु। यत् कर्म अस्ति न अस्माकं, तत् कर्म सम्यक् प्रकारेण करणीयं, तत् उत्तमरीत्या। तदर्थमेव अहं यत्र कुत्रापि गच्छामि, ह्यः विलम्बेन कक्षां किमर्थं स्वीकृतवान्, यतोहि जानामि अन्यथा न तु इतः भवितुं शक्नोमि, न तत्र भवितुं शक्नोमि, नात्र न तत्र। तदर्थमेव मम चिन्तनं भवति यत् पाठयामि चेत् भवन्तः सम्यक् प्रकारेण अधिकाधिकं मत्तः स्वीकुर्वन्तु। तत्र समययापनं न स्यात्। भवन्तः कुत्रापि पाठयन्ति चेत् समययापनं न कुर्वन्तु। सम्यक् रीत्या पाठयिष्यन्ति, तदा छात्राणामपि रुचिः भवति, तथा च ते प्रसन्नाः भूत्वा पठन्ति। अग्रे ते यत्र कुत्रापि मिलन्ति भवन्तः सम्माननं करिष्यन्ति। किन्तु यदि भवन्तः सम्यक् पाठनं न कुर्वन्ति, तदा किं भवति? तदा एवं भविष्यति यत् पश्यन्ति, भवन्तः सम्मुखे अपि भविष्यन्ति, तथापि किमपि न करिष्यन्ति। प्रणाम, नमस्ते, गुड मॉर्निंग न किमपि न। एवं भविष्यति यत् परिचिनोति एव न। तर्हि यदि भवन्तः सम्यक् पाठयन्ति, ताडयन्ति, समस्या नास्ति, न ताडनमपि आवश्यकम्, अधिकलालनमपि न समीचीनं नास्ति। अहं तु यत्र भवामि ताड़नेन सह लालनं करोमि। ज़्यादा रोने लगे तो कुछ टॉफ़ी वगैरह जो कुछ रहे, यथा एकस्मिन् विद्यालये अहं पाठयानासं तु तत्र यस्य बालकस्य जन्मदिवसः भवति स्म, जन्मदिनाङ्कः, सः टॉफ़ी चॉकलेट इत्यादिकं शिक्षकेभ्यः ददाति स्म, स्वकक्षायां सर्वेभ्यः मित्रेभ्यः ददाति स्म। तु आनयति तु अहं स्वस्यूते अपि टॉफ़ी स्थापयामि स्म अथवा चॉकलेट। यः ददाति तस्मै अहं द्वितीय यत् मम पार्श्वे भवति तत् स्वीकृत्य द्वितीयं ददामि। मेरी तरफ से ये है, उनका रख लिया, उनका वाला अगर कोई दूसरा आया तो उनका वाला दूसरे को दे दिया ना। तो एवं करोमि स्म। अथवा यत् ताड़यामि, जब रोने लगे ज़्यादा तो ये खा लो, अब रोए तो और मारेंगे ना। तो ताड़नमपि मत्या करणीयम्, बुद्धिप्रयोगं कृत्वा। चलतु, प्रायः अभवत् एव। इदानीं भवन्तः अत्र द्रष्टुं शक्नुवन्ति, PDF अहं प्रेषितवान् अस्मि एतस्य। इदानीम् इकारान्त पुल्लिङ्गशब्दानां त्रिषु वचनेषु पदाभ्यासं करिष्यामः। यथा कपिः अस्ति, कपीस्तः कपयः सन्ति। कपिः कपी कपयः, मुनिः मुनी मुनयः, ऋषिः ऋषि ऋषयः, गिरिः गिरी गिरयः, यतिः यति यतयः। एवम् अत्र अभवत्। इदानीं त्रिषु वचनेषु वयं पदाभ्यासं करिष्यामः। तर्हि कश्चित् एकः पाठयेत् अथवा अहं पाठयामि, भवन्तः पठन्तु। मुनिः मुनी मुनयः, वदन्तु।
सारथिः सारथी सारथयः इदानीम् अहं केवलं प्रातिपदिकमेव वदिष्यामि। व्याधि निधि उपाधि वनस्पति अतिथि बाबा पठन्ति अतिथि अतिथि अतिथयः अतिथयः न अतिथि अस्ति पूर्वं तकारः अनन्तरं थकारः अतिथिः अतिथि अतिथयः इदानीम् उकारान्त पुल्लिंग शब्दानां त्रिषु वचनेषु पदाभ्यासं करिष्यामः। यथा तरुः अस्ति तरुस्तः तरवः सन्ति तरुः तरु तरवः गुरुः गुरु गुरवः भानुः भानु भानवः इषुः इषु इषवः हिन्दुः हिन्दू हिन्दवः भीरुः भीरु भीरवः। नाम आरंभे प्रातिपदिके यदस्ति तस्मिन् विसर्गं योजयन्तु। अनन्तरं तत्र दीर्घ इकारान्तम् अस्ति चेत् दीर्घ इकारान्तं कुर्वन्तु, उकारान्तम् अस्ति चेत् दीर्घ उकारान्तं कुर्वन्तु। अनन्तरं वः इति योजयन्तु। तस्मिन् इषु अस्ति उकारं त्यक्त्वा अवः इति योजयन्तु। इषवः हिन्दवः भीरवः गुरवः मानवः इत्यादिकम्। अत्र वयं त्रिषु वचनेषु पदानि द्रष्टुं शक्नुमः। तर्हि विष्णु वदन्तु। शम्भु शिशु शिशवः साधु सुधा महोदय वदतु भवती। भिक्षु गौरव महोदय भवतः नाम सुधा अस्ति वा? नाम स्वीकृतवान् चेत् सः अथवा सा एव वदेत्। इदानीं वदतु भवान्। आं महोदय। इदानीं वदतु। दयालु अन्ये म्यूट् भवन्तु। अनुष्ठा वर्मा बहु वदति, भवती वदतु इदानीं। परशु अन्ये म्यूट् भवन्तु। पुनः वदतु एकवारं भवती। पशु पशु पशवः। यदि अत्र परशुः अस्ति तदा पशु। अरे परशुः परशुः फर्सा गणासा परशुरामः यः स्वीकृतवान् आसीत्। देवी तत्र मध्ये रकारं योजयतु। अत्र का समस्या? चलतु। देवेश महोदय भवान् वदतु। विष्णु विष्णु विष्णव। अस्तु। लकार लकार लिट् लकार लोट् लकार। बहु सम्यक् बहु सम्यक् शोभनम्। अत्र लकार किमर्थं योजितवान्? ऋकारान्त पुल्लिङ्ग शब्दानां त्रिषु वचनेषु पदाभ्यासं कुर्मः।
यथात्र अस्ति अभिनेता, अभिनेता अस्ति, अभिनेतारौ स्तः, अन्ये म्यूट् भवन्तु, अभिनेतारः सन्ति, अभिनेता, अभिनेतारौ, अभिनेतारः। अत्र पश्यन्तु ऋकारान्तपदस्य कस्मादपि ध्वनिः आगच्छति, कस्य उद्घटितम् अस्ति आडियो? अत्र ऋकारान्तपदं पश्यामः। अभिनेता, अभिनेतारौ, अभिनेतारः, विधाता, विधातारौ, विधातारः, श्लोकस्मर्ता, श्लोकस्मर्तारौ, श्लोकस्मर्तारः अथवा स्मर्ता, स्मर्तारौ, स्मर्तारः, द्रष्टा, द्रष्टारौ, द्रष्टारः। अत्र किमस्ति? सम्बन्धवाचकेषु किञ्चित् आकारान्तं मध्ये न भवति, यथा पिता, पितरौ, पितरः, भ्राता, भ्रातरौ, भ्रातरः। अत्र भिन्नप्रकारेण भवति। अन्यानि पदानि तु न, यथा अत्र दत्तमस्ति रक्तवर्णीयेषु न, पिता, पितरौ, पितरः, भ्राता, भ्रातरौ, भ्रातरः, जामाता, जामातरौ, जामातरः। अत्र सम्बन्धवाचकेषु ऋकारान्ते अत्र आकारान्तमिति न योजयामः। अन्यत्र सर्वत्र कर्तारौ, वक्तारौ, श्रोतारौ, नेतारौ, जेतारौ, वेत्तारौ, अधिवक्तारौ, न अध्येतारौ, अभियन्तारौ इत्यादिकम् अत्र एवमेव भविष्यति। समस्या तु नास्ति एतावत्, यतोहि अद्य समापनीयमस्ति किञ्चित्। यत् भवतां रोचते, यस्मिन् रुचिः नास्ति तन्न यत् रोचते, रुच धातूनां प्रयोगे चतुर्थी विभक्तेः प्रयोगः भवति। पयोहिमम् ऐस्क्रीम् न, बालकाय पयोहिमं रोचते। तर्हि यत्र यस्मै रोचते तत्रैव चतुर्थी विभक्तिः करणीया। यत् पदमस्ति तस्मिन् न करणीया, न कि पयोहिमम् आइसक्रीम अच्छी लग रही है तो आइसक्रीम में चतुर्थी विभक्ति करनी है, ना ना। यस्मै रोचते, जिसके लिए अच्छा लगता है, ना, तत्र चतुर्थी विभक्ति भवति। बालकाय पयोहिमं रोचते, तर्हि यतोहि बालकाय रोचते न, अत्र भवति यस्मै कस्मैचिदपि रोचते तत्रैव चतुर्थी विभक्तिः भविष्यति। या वस्तु अस्ति न, यत् रोचते तस्मिन् न, यस्मै रोचते तत्रैव चतुर्थी विभक्तेः प्रयोगः भविष्यति। ज्ञातवन्तः? तत्र अस्ति सूत्रं रुच्यर्थानां प्रीयमाणः इति। तर्हि रोचते क्रियायोगे पि यस्मै रोचते तत्र चतुर्थी विभक्तिः भवति। कथम् इति वयं प्रयोगं द्रक्ष्यामः। इक्षुदण्डः रोचते, इक्षुदण्डः रोचते, तर्हि अत्र किमस्ति? कस्मै रोचते इति प्रश्नः भवति। इक्षुदण्डाय रोचते, रोचते इति अस्ति न, इक्षुदण्डाय रोचते इति न वदति। किं? कस्मै रोचते, किसके लिए अच्छा लगता है? अच्छा लगता है, सर्वप्रथम रोचते अच्छा लगता है। क्या अच्छा लगता है? किम रोचते? इक्षुदण्डः, ईक् का डंडा न, सुगर केन किं वदन्ति? सुगर केन तो चीनी भवति, ईक् के लिए क्या बोलेंगे? कैन शुगर। किम? सुगर केन एव, सुगर केन एव। अस्तु, जो होगा हमसे क्या मतलब है। वयं संस्कृतं पठामः। इक्षुदण्डः जान गए, हिन्द्याम् ईक् डंडा न, तावदेव वरम्। कस्मै रोचते? गज, गजाय, गजाय इक्षुदण्डः रोचते। तत्रैव अग्रे अस्ति मित्र, मित्राय मधुरं रोचते। मित्र अस्ति कश्चित् नपुंसकलिङ्गपदम्। अत्र नपुंसकलिङ्गेऽपि तृतीयातः आरभ्य पुल्लिङ्गवदेव रूपाणि चलन्ति, अतः मित्राय मधुरं रोचते। अत्र अस्ति अग्रे पिपीलिका, पिपीलिका इत्यस्य यथा रमा रमायै, राधा राधायै, पिपीलिका पिपीलिकायै, पिपीलिकायै गुडः रोचते, गुडः रोचते कस्यै रोचते। अत्र किमस्ति? कस्मै, स्त्रीलिङ्गे कस्य इति भवति न, तर्हि कस्यै रोचते? पिपीलिकायै रोचते। अग्रे अस्ति युवती, युवत्यै, युवत्यै व्याकरणं रोचते। युवती को व्याकरण अच्छा लगता है, युवती के लिए व्याकरण अच्छा लगता है, तर्हि युवत्यै व्याकरणं रोचते। इदानीं रोचते इति क्रिया प्रयोगे इदानीं केचन प्रश्नाः सन्ति, एतेषां प्रश्नानां वयम् उत्तरं दद्मः। कस्मै नवनीतं रोचते?
उत्तरे तत्र कृष्ण इति पदमस्ति, अस्मिन् वाक्यप्रयोगं कृत्वा वक्तव्यं। कस्मै नवनीतं रोचते? कृष्णाय कृष्णाय नवनीतं रोचते। सम्यक्। तत्र कृष्ण इत्यस्य अकारान्तः अस्ति, अतः स चतुर्थी विभक्ति एकवचने कृष्णाय। कस्यै वेणुवादनं रोचते? न राधा। राधायै वेणुवादनं रोचते। कस्यै पारिजातपुष्पं रोचते? रुक्मिण्यायै पारिजातपुष्पं रोचते। रुक्मिण्यै पारिजातपुष्पं रोचते। इदानीं पश्यामि अधिकः अस्ति वा? एकनिमेषः। इतोपि तु मन्ये स्वः एव भविष्यति, अधिकः अस्ति, न भवितुं शक्नोति अद्य। अथवा यदि भवन्तः वदन्ति एकवारं, प्रायः तु सर्वे पठितवन्तः एव न? पाठयामि, अद्य समापयामि एव। 10 निमेषः इतोपि किञ्चित् तिष्ठन्तु भवन्तः। 9-10 मध्ये समाप्तिर्भविष्यति। नमः, स्वस्ति, स्वाहा, स्वधा, अलम, वषट् एतेषां पदानां योगे अपि चतुर्थी विभक्तिः भवति। कथम् इति? यथा बहवः वदन्ति न ओम नमः शिवाय, तर्हि ओम तु तत्र अस्ति, दोषः न स्यात् तदर्थमेव। द्वितीयं महामन्त्रवत् तत्र अस्ति ओम, ओंकारस्य जापः, तस्य वाचकः प्रणवः। ईश्वरस्य यदा वयं योगदर्शनं योगशास्त्रं पठामः, योगसूत्रे तत्र लिखितमस्ति सर्वप्रथमं ईश्वरविषये, तदनन्तरं तत्र लिखितमस्ति तस्य वाचकः प्रणवः। इत्युक्ते ईश्वरस्य वाचकः, ईश्वर का वाचक प्रणव है। ओंकार का नाद, ओम का जाप करना ही। आप किसी का को नहीं जपते हैं, किसी की पूजा नहीं करते हैं, केवल और केवल प्राणायाम करिए, ओम का जाप करिए। आप सभी जिसका भी ध्यान करना है, यह कश्चिदपि अस्ति न। अत्र तर्हि शिवाय नमः अपि वक्तुं शक्नुमः। अत्र दोष नहीं है कि ओम शिवाय नमः तो कहें अरे मंत्र गलत पढ़ रहे हैं। मंत्रः समीचीनः अस्ति, यतोहि संस्कृते क्रमभेदः न भवति। शिवाय नमः मित्र, मित्राय नमः दुर्गा, दुर्गायै नमः सरस्वती, सरस्वत्यै नमः। कस्मै नमः? तर्हि सूर्यः, सूर्याय नमः। कस्यै नमः? अंबिका, अंबिकायै नमः। अत्र नमः भवतु अग्नये स्वाहा, न इंद्राय स्वाहा, वरुणाय स्वाहा। अत्र हवन कार्यक्रमः न चलति, अताधिकं न वदामि न। सर्वेषां देवानाम् अथवा देवीनां वयं तत्र स्वीकृत्य कर्तुं शक्नुमः। तर्हि स्वस्ति, स्वस्ति इत्युक्ते कल्याणवाचकं वदतु न। भवते स्वस्ति, भवद्भ्यः स्वस्ति, न भवतीभ्यः स्वस्ति। तत्र नाटकं यदा वयं पश्यामः, तत्र स्वस्ति कल्याणमस्तु, कल्याण हो। किसके लिए कल्याण हो? स्वस्ति भवते, आपके लिए कल्याण हो। भवत्यै स्वस्ति, आपका कल्याण हो, न आपके लिए आशीर्वाद, आशीर्वादस्वरूपं तत्र स्वस्ति इत्यस्य प्रयोगः भवति। स्वधा अलम वषट्, अलम पर्याप्तम् इत्यर्थे भवति न। वषट् इति अपि तत्र यथा स्वस्ति स्वाहा एतेषाम् एव समानार्थकपदम् अस्ति। तर्हि वषट् न, एतेषां पदानां योगे अपि चतुर्थी विभक्तिः भवति। इदानीम् अग्रे चलामः। तदा क्रुध्यति न ईर्ष्यति। श्रीकृष्णः कंसाय क्रुध्यति। तर्हि अत्र नमः, स्वस्ति, स्वाहा, स्वधा, अलम, वषट्, रोचते इत्यादीनां पदानां योगे चतुर्थी पठितवन्तः। किंतु अग्रे क्रुध्यति, क्रोध करते हैं जिस पर, द्रोह्यति, द्रोह करते हैं, असूयति, असूया भवति, ईर्ष्यति, ईर्ष्या भवति। अन्ते किम् अस्ति? स्पृह्यति न, स्पृहा, असूया, ईर्ष्या, द्रोह इत्यादयः क्रोधः यत्र आगच्छन्ति यस्मै तत्र चतुर्थी विभक्ति भवति। जिस पर हम क्रोध करते हैं, जिस पर द्रोह करते हैं, जिससे ईर्ष्या करते हैं, जिससे असूया करते हैं ना, तो इन सब उनमें चतुर्थी विभक्ति का प्रयोग करेंगे न। यथा भाजपा कांग्रेस पक्ष विपरीतं कुर्मः। कांग्रेस पक्षः भाजपा पक्षाय ईर्ष्यति, द्वितीय छात्रः प्रथम छात्राय ईर्ष्यति, स्वामी सेवकाय ईर्ष्यति, द्रुह्यति, क्रुध्यति। अत्र स्वामी सेवकाय क्रुध्यति। कितना भी अच्छा काम कर लें, स्वामी को डांटना ही है ना। कई बार होता है कि नहीं डांटेंगे तो बिगड़ जाएंगे, इति विचिन्त्य करोति। तर्हि अत्र पदानि दत्तानि सन्ति। एतेषां पदानां द्वित्राः
वाक्यप्रयोगं कुर्वन्तु मित्राः जनाः, अनन्तरम् अग्रे चलिष्यामः। विजयकुमारी महोदय वदतु वाक्यं। नमः, स्वस्ति, स्वाहा, स्वधा। हाँ। देवाय नमः। देवाय नमः। अग्ने वषट्। पर्याप्तम्, एकमेव वाक्यं पर्याप्तम्। अग्नये वषट् देवाय नमः। अनुष्ठे भवती वदतु। यः न उक्तवान् अन्ते गमनात् प्राक्। उत्तराय स्वस्तिः। उत्तराय स्वस्तिः। स्वस्तिः अथवा स्वस्ति? स्वस्ति। विसर्ग लगा अस्ति। विसर्ग लगा अस्ति ही। यथा तत्र मेरठ प्रान्तस्य समीपस्थाः ये सन्ति तत्र बहवः सन्ति ये तत्र अस्ति स्थाने अस्ति इत्यस्य वदन्ति। यथा अत्र मम बिहारे संगठनमन्त्री आगतवान् अस्ति, आरम्भे वदति स्म अस्ति हि गोपाल जी कथम् अस्ति हि, एवमेवं वदति स्म। चलतु तर्हि एतेषां वाक्यप्रयोगं भवन्तः कुर्वन्तु, अधिकं कठिनं नास्ति। अहं प्रायः उक्तवान् एव। देवेश महोदय अद्य भवतः सुभाषितम् आसीत् न? भवान् सुभाषितम् उक्त्वा विरमतु, अनन्तरं शान्तिमन्त्रं यस्य आसीत् कुर्मः। सुरभि महोदय अपि वक्तुम् इच्छति चेत् सुभाषितं वक्तुं शक्नोति। तर्हि देवेश महोदय भवान् वदतु सुभाषितं। नीर्क्षीर विवेके हंसलस्य त्वमतने सुचेत विश्वामित्र दुनाय कुलव्रत पाल्यस्तिक। अर्थात हे हंस किम पठाती? गूगल बाबा से खोले हैं क्या? ना महोदय। हाँ, या तो भवान याद करके पठती। हाँ महोदय। हाँ, तो या तो आपको गलत याद है या तो आपने जहां से लिखा है या पढ़ा है उसने गलत लिखा है। नहीं सर, गलत याद हो गया होगा। लीर क्षीर विवेके हंसलस्य तुम्हें उतने सुचेत विश्वामित्र दुनाय कुलव्रत पाल्यस्तिक। शुद्धम् अस्ति। भवान् प्रेषयतु, अहम् एकवारम् अन्वेषणं करिष्यामि। सुरभि महोदय भवती कर्तुं शक्नोति? आम् महोदय। विद्या विवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साधो विपरीतमेतद्ध्यानाय दानाय च रक्षणाय। अर्थं दुष्टस्य विद्या विवादार्थम् एव भवति, तस्य धनं मदाय शक्तिः च अन्यान् पीडयितुम् एव। परन्तु सज्जनस्य तु विद्या ज्ञानाय दानाय धनं दानार्थं शक्तिः रक्षणार्थं च भवति। धन्यवाद। अस्तु, सम्यक्, शोभनम्। अद्य शान्तिमन्त्रः कस्य अस्ति? आम् महोदय। गौरव महोदय करोतु शान्तिमन्त्रम्। सर